हरि ओम नमो नमः भवान कहा मम नाम नारदः अहम् विद्यार्थः कुत्र गच्छति अहम् विद्यालये गच्छामि पथम् अस्ति कलम अस्ति पथम् अस्ति पुस्तकं कुत्र अस्ति अहम् पुस्तकं स्मृतव्यं Ширам асти, будхи насти. Адья, Баван, Махабага, этот пустакам, Уттамам, Бавади, этот Бавадия. Ича, асти, ганьям, а нет асти. Коше, пашьятам. Коше. Коше, шатам, рупи касти. Парьяптам, Даниадаха. Hare Krishna. One act play. In Sanskrit, Ekangika. Adhyaham Sanskrita Sambhasana Samandhe Kinchi Sikhyam Dadami. Sarve Dhyana Prabhu Sunavantu. Mama Vishayau Basaraha Samayacha. Basaraha. Adhya Sanivasaraha Prayogaha. Adhya Sanivasaraha. स्वरविवासरः परस्य सोमवासरः प्रपरस्य मंगलवासरः अद्य शनिवासरः ह्य शुक्रवासरः प्रपरः गुरुवासरः प्रपरः बुधवासरः भवान सर्वे अवगंतवत् अवगंतवत् भवान सर्वे अवगंतवत् समय इन संस्कृत सपाद एक वादनम 130 सार्ध एक वादनम 145 पादनो द्वे वादनम पादन त्रि वादनम त्रय वादनम भागवतम क्लास विद स्मॉल क्वेश्चन इन एंट्री And it's like guru and disciple. I mean, guru disciple connection, and you are also included. we try. Okay. Adya Shanivasarava, aduna sartha ekavadanam, shmatvagudam kaksha asti. Guruji, Krishna kutra asti. Uttamam prashna. Om Namo Bhagavate Vasudevaya Namo Bhagavate Vasudevaya Shrinvatam Svakatha Krishna Punya Shravana Kirtana Hridyantastokhya Badrani Vidunoti Suhrit Satam Krishna, Tatrasti, Vasudev, Sarvatrasti, yes, and Mahridaya, Hridaya Mamakaha, Krishna Api, Tat Asti, Samadhi, Krishna Sukhrit Satam. धन्यवाद श्रीमद्भागवतस्य गायकः नाम किं श्रीमद्भागवतस्य गायकः नाम किं भवतु नाम वक्तुं सुखदेव गोस्वामी सुखदेवस्य गुरु नाम किं सुखदेवस्य Guru Nama Vyasadeva. Okay. So now we are going to present one small drama. Very famous. Always Prabhupada tells this story of a boatman and a scholar. One boatman. So everyone knows. Ekaha Navikaha, Ekaha Vidwan, Tayoho Samvadaha. Esha Katha. अस्ति एकस्य नाविकस्य विद्वतश्च स चिरकालो प्रान्ते
लंदन देशात देशतः उच्च शिक्षां गृत्वा तस्य ग्रामे वृंदावने आगच्छति। अहम् अनेक वर्षोपरान्ते लंदन देशतः उच्च शिक्षां गृहीत्वा मम ग्रामे आगच्छामि। अत्र मार्गे एका नदी अस्ति, एकः नाविकः द्रष्टुं शक्नोमि अहं, तस्य पार्श्वे गत्वा तां पृच्छामि अहम्। हरिहराय नमः कृष्ण जादवाय नमः। हे नाविक, भवतः नाम किम्? मम नाम सन्दीपनि मुनिः, भवतः नाम किम्? मम नाम माइकल जैक्सन, अहम् लंदन देशतः उच्च शिक्षां गृहीत्वा आगच्छामि अधुना मम ग्रामं वृंदावनम्। अहम् अधुना वृंदावने गन्तुम् इच्छामि। अहो, भवतः मुखं परिचितं प्रतीयते, किं त्वं सैव माइकललाल जयकिशन किम्? जह बाल्यकाले वृंदावनस्य मार्गेषु अत्र तत्र सर्वत्र क्रीडां अकरोत् बालकैः सह? हो, हे नाविक, बाल्यकालस्य वार्तां मा कुरु अधुना। अधुना अहं सा पुरातनः माइकललाल जयकिशन नास्मि। अधुना अहं माइकल जैक्सन। अधुना अहं अत्यंत विद्वान युवकः, पाश्चात्य देशवासी, ग्रीन कार्ड होल्डर, हरित पत्र धारी। माइकल जैक्सन? आम, मम पुरातन परिचयः मा स्मर, मम अधुना यमुनायाः पारे नयतु। अस्तु, मम कार्यमेव एतत्। अहं प्रतिदिने जनेषु तत्रतः अत्र, अत्रतः अत्रतः तत्र नयामि। न, अहं तत्र गन्तुं न इच्छामि अधुना। बहूनि कार्याणि सन्ति अधुना मम कृते अस्मिन् संसारे। अहं केवलम् अत्रतः तत्र गन्तुम् इच्छामि। आगच्छतु भवान्, उपविशतु। हरिहरय नम कृष्ण जादवाय नम, गोपाल गोविंद राम श्रीमधुसूदन। हे नाविक, किम गायसि त्वम एतत् पुरातनम गीतम? हे महोदय, अहम कृष्णस्य कीर्तनम गायामि। श्रीमद् भगवत गीतायां श्री कृष्णः स्वयमेव कथयति, तस्मात् सर्वेषु कालेषु माम अनुस्मर युद्ध च, अर्थात सर्वदा एव मम स्मरणं कृत्वा सर्वाणि कार्याणि कुरु। हे नाविक, त्वं किं पुरातनं कपोल कल्पनां वदसि? अधुना युग परिवर्तितः, अधुना सर्वाणि कार्याणि आंग्लो भाषायां प्रचलन्ति। आंग्लो भाषां न जानासि किं त्वं? कदा विद्यालयं गतवान् न वा किम्? महोदय, अहम् एकः निर्धनः नाविकः। अहम् किम्, मम पिता, प्रपिता अपि कदापि विद्यालयं गतवन्तः। अहम् आङ्ग्लभाषा न जानामि। अहम् केवलं जानामि हरेर्नाम हरेर्नाम हरेर्नामेव केवलं, कलौ नास्तैव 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 गतिरन्यथा। भज गौरंग कह गौरंग लह गौरंगे रो नाम रे। यूजलेस गाय। रे मूर्ख, तुम आंग्लो भाषा ना जानासी, तुम ना अवगतम यत अधुना यदा शिशु जन्म ग्रहणम करोति तदा सह आंग्लो भाषायां रोदनं करोति, आंग्लो भाषायां खादसि, आंग्लो भाषायां हसति च। त्वं आंग्लो भाषां न जानासि,
tava panch vinshati pratishat jivanam vyartham abhavat. Pratirata jivanam vyartham kim karaniyam adhuna maya aham kevalam harinama kirtanam karishyami evam mama jivana yapanam shri krishna charanashraya karishyami. Hari Haraye Nama Krishna Jadavaye Nama. Chal gach aho aho kastam esham nokayam mama samaya vyarthah bhavati kinchit vartam karomi aduna mam mitrena saha. Hello, kaha, Johnny, how are you, man? Namo namah, katham bhavan? Aham adhuna ekasmin puratan nokayam upavishami upavishya yamuna pare gachhami mama grame vrindavane. Atra ekaha nirakshara navikaha asti saha kinchit api na janati asmin sansare kim prachalati adhuna. Mahoday, etat kim? Re murk, tvam na janasi? Etat durbhash yantram. Durbhash yantram? Etena saha vayam atrataha durataha anyatra sarvatra vartam kartum shaknumaha tvam kinchit na janasi. Tav panchashat pratishat jivanam vyartham abhavat. Hare Krishna, aham tarhi adhunapi harinamashraya gruhitva jivan nirvah karishyami. Hari Haraye Nama Krishna Jadavaye Nama. Navah kampayati cha. Hey Navik, kim bhavati etat? Navah kimartham kampayati? Mahoday, chakravata ayati pratiyate maya. Bahu tibra vrushtihi bhavishyati apicha. Tari kim karaniyam adhuna? Santaranam na janati kim bhavan? Santaranam na jananmi aham. Mahoday, bhavan anglobhasam adhitovan. Aam. Durabhasayam yantram api prayuktavan. Aam. Kintu santaranam prasikhyanam na praptavan. Na. Mama pancha rata jivanam vyartham. Kintu bhavatah satapratisatam jivanam vyartham. Hari Hari Haraye Nama Krishna Jadavaye Nama. Hare Krishna. Dina Charya ISKCON Bhagavata Mahavidyalaya. Sarda Chaturwadane Bhaktaha Ekatra Agachanti Mandire Mangala Arati Sevita Sri Sri Radha Gopinath. Archakaha Sri Krishna Bhagavan Sahadupa Dipa Argyam Puspam Chamaram Cha Vyanjanam Arpayati. Anataram Sri Krishna Bhagavan Bhaktaha Ekatra Agachatya Gayanam Karoti Nrutyam Karoti Bhakta Guru Asta Gayanam Kritwa Sri Krishna Gurum Cha Tushyanti. Sapada Saptawadane Bhaktaha Ekatra Agachanti Mandire Guru Pujam Karoti Anantaram Srimad Bhagavatam Patanti. Sarda Astawadane Prasadam Sewa Kurwanti. Prasade Sewa Kurwanti. Oh, Prasad Kim Prasadam Kim Asti Odanam Sakam Supa Charotika. Sarda Dasawadane Bhakta Ekatra Kaksyanam Agachanti Tatra Srimad Bhagavatam Patanti Sanskritam Sambhasanam Sanskritam Vyakaranam Sarpada Chaturwadane
kaksa samatta sarda caturwadani bhakta ekatra agacantri prakoste prasada sewanam kurwanti esa asmakam dinacharya asti. Militva kincit mishthanam pakkavan adhana sarve jana icchati ki ahameva sarvam khaditam icchami tari vayam sarve drashtuma ki katham te khadati esa natakasya matlab kim saram shast etat bahu madhuram mishthanam asti mama iccha sampurnam khadetum asti agam sarvam khaditum icchami. Patam khadami. Astu astu astu. Ekaha parikalpana upayam asti. Adya ratrav yaha samyak sapnam dashyoti tasya kite sarvam mishtanam milishyati swaha. Swaha. See. Sarve. भवतः किमपि सपना दृष्टवान् वा? अहम् अति सुन्दर सपना दृष्टवान्. किं किम्? अहम् इन्द्रलोके गत्वा. इन्द्रलोके? इन्द्रलोके गत्वान् तत्र इन्द्रस्य महोदय अहं सोमरस पीतवान्. सोमरस सम्यक्. भवान् किं दृष्टवान्? भवान् किं दृष्टवान्? गुड् क्वश्चन्. अहम् एक उत्तम स्वप्नं दृष्टवान्. किं स्वप्न? अहं ब्रह्मा महादयेन सह वार्ता कीर्तवान्. गीतवान् उत्तमं स्वप्नम्. अहमपि एकः स्वप्न दृष्टवान्. किं? अहं शिवलोक गतवान् कैलासं. तत्र शिवेन सहित तांडव नृत्य कृतवान्. अहं सेल्फी अपि आनीतवान्. सेल्फी शो पश्यतु. एडिटेड् एव अस्ति. एडिटेड् अस्ति तव. न एडिटेड् नास्ति. एतत् सम्यक् शिवेन सहित पश्यतु. मिथ्या वदति भवान्. भवान् किमपि दृष्टवान्? अहं न गतवान् किं कुत्रैव. हनुमान् आगतवान्. कदा? रात्रौ हनुमान् आगतवान्. सः उक्तवान् भवान् सहु सम्यक् बालक अस्ति. अतः सः उक्तवान् भवान् सम्यक् बालक अस्ति तर्हि सर्वं मिष्टान्नं खादतु. किमर्थं भवान् न सर्वं खादितवान्? किमर्थं भवान् सर्वं न आहूतवान्? अहम् आहूतवान्. अहं त्वम् आहूतवान्. त्वम् आहूतवान्. त्वम् आहूतवान्. भवता इन्द्रलोके आसीत्. भवता ब्रह्मलोके आसीत्. भवता शिवलोके आसीत्. अहं किं करणीयम्? अहम् आवयत्मां. भवान् न श्रुतवान्. अहं खादितवान्. एक गीतं गायामः. मृदपि च चन्दन अस्मिन् देशे ग्रामो ग्रामः सिद्धवनं यत्र च वाला देवी स्वरूपा वालाः सर्वे श्रीराम वालाः सर्वे श्रीराम. हरिमन्दिरमिदमखिलशरीरं धनशक्ति जनसेवायै यत्र च क्रीडैव नराज धेनोर्माता परमशिवा धेनोर्माता परमशिवा. नित्यं प्रातः शिवगुणगान दीपनुति खलु शत्रुपरा यत्र च वाला देवी स्वरूपा वालाः सर्वे श्रीराम वालाः सर्वे श्रीराम.
भाग्य विधायी निजित कर्म यत्र समाश्रियमर्जयति त्याग धनानां तपोनिधीनां गाथां गायति कविवाणी गाथां गायति कविवाणी गंगा जलमिव नित्य निर्मलं ज्ञानं संस्तति याति वाणी यत्र च वाला देवी स्वरूपा वाला सर्वे श्रीरामा वाला सर्वे श्रीरामा यत्र नैव सुदेह विमोह युद्धरतानां वीराणां यत्र हि कृषकः कार्यरतः पश्यति जीवनसाफल्यं जीवनलक्ष्यं न हि धनपदवी यत्र च परशिवपदसेवा यत्र च वाला देवी स्वरूपा वाला सर्वे श्रीरामा वाला सर्वे श्रीरामा मृदपि च चन्दन अस्मिन् देशे ग्रामो ग्रामो सिद्धवनं यत्र च वाला देवी स्वरूपा वा सर्वे श्रीरामा वाला सर्वे श्रीरामा वाला सर्वे श्रीरामा वाला सर्वे श्रीराम नमो नमः मम नाम कलियुग अहम् अधार्मिक जनस्य मित्रम् धार्मिक जनस्य शत्रुम् मम द्वेजनस्य भयम् परीक्षित महाराज द्वयम् भक्तिवेदान्त स्वामी प्रभुपाद मम कीर्ति सर्वत्र प्रसारयति मम कीर्ति किम् पशुघातन् गौघातन् मम कीर्ति नसापा वेश्यावृत्तिः गर्भपात् युद्धं कलह दम्भ किन्तु एकं समस्या वेदशास्त्रं सर्वे जनाः वेदशास्त्रं पठन्ति जीवनं ध्येयं जानन्ति जीवनं ध्येयं किं हरिनाम हरे नाम हरे नाम हरे नाम केवलं कलो न नास्ते जगतस्य जनाः संस्कृत न जानन्ति वेदशास्त्र संस्कृत अस्ति जगतस्य जनाः संस्कृत नास्ति संस्कृत नास्ति जीवनं ध्येयं न जानन्ति हरिनाम न जपन्ति मम कीर्ति यत्र तत्र कुत्र सर्वत्र प्रसार्यति मम सहभागिनी माया देवी प्रसन्ना अस्ति पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे ज्ञानवैभवं वेदवाङ्मयं लसतु यत्र भवभय मुनिभिः कः कः अस्ति कस्य धैर्यं मम राज्ये मम चुनौती अहं गच्छामि एवं पश्यामि पठत संस्कृतं वदत संस्कृतं लसत संस्कृतं चिरं गृहे गृहे पुनरपि
नमस्ते महोदय. नमो नमः महादेव. नमो नमः महापुरुष. हरे कृष्ण. मम नाम महापुरुष कली. मम समाज सेवा करोमि. भवान कः? मम नाम धीरत आत्मदास. अहम संस्कृत रक्षक. भवान देवर्षि नारद शिष्य? ना मम नाम धीरत आत्मदास. अहम कृष्ण भक्त एवं संस्कृत रक्षक अस्ति. संस्कृत रक्षक अस्ति. महोदय, संस्कृतं किमर्थं पठन्ति? संस्कृतं उपयुक्त विषय नाह अनुपयुक्त विषय. संस्कृतं न पठन्ति अनुपयुक्तः. अंग्रेजी भाषा पठन्ति. एंड बी लाइक मी, यू नो, बी लाइक मी. संस्कृतं भाषं व्यर्था. कलिबहादुर मम वाक्य शृण्वन्तु. अहम संस्कृतस्य रक्षक. इदानी आधुनिक युग इदानी सर्वलोक आंग्लभाष्य धावितः. मम एक इच्छा अस्ति. अहम सर्वस्य संस्कृतं शिक्षा ददामि लोके जन. महोदय, संस्कृतं भाषं डू वाट एवर यू लाइक. कली महादय पश्यताम ते मम शिक्षक अस्ति. एतत् मम युग. मम विनाश असंभवः. मम विभिन्न मार्गः प्रयोगः आईबीएम प्रयासः विफलः. मम कलियुग मम खलनायकः. नमो कलियुग महाराज. पुनः मिलामः. मम नाम सत्यम दास. अहम विद्यार्थी. अहम संस्कृत पठामि. मम शिक्षकः नाम कृष्णदासः. मम शिक्षकः सम्यक् पाठयति. मम पाठशाला मन्दिरे अस्ति, किन्तु पुजारी मन्दिरे न वसति. अहम् अत्र वसामि. शिक्षकः अन्यत्र अस्ति. मम शिक्षकस्य पुत्रस्य नाम गोकुल. सः विविधान् विषयान् सम्यक् पाठयति. एक छोटी सी पोयम इसी में से पढ़ देता हूँ. लोकहितं मम करणीयं. मनसः सततं स्मरणीयं. मनसः सततं स्मरणीयं. वचसः सततं वदनीयं. लोकहितं मम करणीयं. लोकहितं मम करणीयं. ना भोग भवने रमणीयं. ना च सुख शयने शमनीयं. आहर्निशं जागरणीयं. लोकहितं मम करणीयं. ना जातु दुःख गणनीयं. ना च निज सूक्ष्म मननीयं. कार्यक्षेत्रे तवर्णीयं. लोकहितं मम करणीयं. लोकहितं मम करणीयं. दुःखसागरे तरणीयं. दुःखसागरे तरणीयं. कष्टपर्वते चरणीयं. विपत्तिविपने भ्रमणीयं. लोकहितं मम करणीयं. गहनारंगे घन अंधकारे. बंधुजनाये स्थितागहारे. तत्र मया संचरणीयं. लोकहितं मम करणीयं. लोकहितं मम करणीयं. मनसा सततं स्मरणीयं. वचसा सततं वदनीयं. वचसा सततं वदनीयं. लोकहितं मम करणीयं. लोकहितं मम करणीयं. न भोगभवने रमणीयं. न भोगभवने रमणीयं.
నచ సుఖ శయనే శయనీయం నచ సుఖ సుఖ శయనీయం లోకహితం మమ కరణీయం లోకహితం మమ కరణీయం అహర్నిశం జాగరణీయం అహర్నిశం జాగరణీయం లోకహితం మమ కరణీయం లోకహితం మమ కరణీయం నజాతు దుఃఖ గణనీయం నజాతు దుఃఖం గణనీయం నచ నిజ సౌఖ్యం మననీయం నచ నిజ సౌఖ్యం మననీయం లోకహితం మమ కరణీయం లోకహితం మమ కరణీయం కార్యక్షేత్రే త్వరణీయం కార్యక్షేత్రే త్వరణీయం లోకహితం మమ కరణీయం లోకహితం మమ కరణీయం దుఃఖసాగరే తరణీయం దుఃఖసాగరే తరణీయం కష్టపర్వతే చరణీయం కష్టపర్వతే చరణీయం విపత్తి విపినే భ్రమణీయం విపత్తి విపినే భ్రమణీయం లోకహితం మమ కరణీయం లోకహితం మమ కరణీయం గహనరణ్యే ఘనంధకారే గహనరణ్యే ఘనాంధకారే బంధుజనాయే స్థితాగహ్వరే బంధుజనాయే స్థితత్తాగహ్వరే తత్ర మయా సంచరణీయం లోకహితం మమ కరణీయం లోకహితం మమ కరణీయం హరే కృష్ణ ఐ యామ్ గోయింగ్ టు టెల్ యు నంబర్ ఏకం ద్వయ వదంతు సర్వే త్రీణి చత్వారి అనేవారి పంచ షట్ కరాభ్యాం ఫట్ సప్త అష్ట సంస్కృత నిష్ఠ నవదశ భాషా ప్రవేశ్ అండ్ ఐ యామ్ గోయింగ్ టు టెల్ యూ వన్ శ్లోక సప్తమీ విభక్తి శ్లోక శైలే శైలే న మాణిక్యం మోక్తిం న గజే గజే సజ్జనా న హి సర్వత్ర చందనం న వనే వనే సర్వేషు పర్వేతు మాణిక్యం న భవతి సర్వేషు గజేషు మోక్తిం న భవతి సజ్జనా సర్వత్ర న భవతి సర్వేషు బదేషు చందన్ వృక్ష న భవంతి హరే హరే కృష్ణ నమో నమః అహం ఏక గీతం గాతుం ఇచ్చుతం సహ గీతం శ్రీ జయదేవ గోస్వామి కృత ప్రళయ పయోది జలే ధృతవానసి వేదం విహిత వహిత చరిత్రమఖేదం విహిత వహిత చరిత్రమఖేదం కేశవద్రీతా మీన శరీరా కేశవద్రీతా మీన శరీరా జయ జగదీశ హరే జయ జగదీశ హరే క్షితిరిహ విఫులతరే తిష్టతి తవ ప్రోష్ఠే ధరణి ధరణ కిన చక్ర గరిష్ఠే ధరణి ధరణ కిన చక్ర గరిష్ఠే కేశవద్రీతా కూర్మ శరీరా కేశవద్రీతా కూర్మ శరీరా జయ జగదీశ హరే జయ జగదీశ హరే వసతి దశన శిఖరే ధరణి తవ లగ్న శశిని కలంక కలేవ నిమగ్న శశిని కలంక కలేవ నిమగ్న కేశవద్రీతా శూకర రూపా కేశవద్రీతా శూకర రూపా జయ జగదీశ హరే జయ జగదీశ హరే
तव कर कमलवरे नखमद्भुत श्रृङ्गम् दलित हिरण्यकशिपूतनु भृङ्गम् दलित हिरण्यकशिपूतनु भृङ्गम् केशवद्रीता नरहरिरूपा केशवद्रीता नरहरिरूपा जय जगदीश हरे जय जगदीश हरे छलय शिविक्रमने बलिमद्भुत वामन वदनख नीरज नित जन पावन वदनख नीरज नित जन पावन केशवद्रीता वामन रूपा केशवद्रीता वामन रूपा जय जगदीश हरे जय जगदीश हरे क्षत्रिय रुधिरमये जगदपगत पापम स्नपयशि पयशिष मिदा भवतापम केशवद्रीता भृगुपति रूपा केशवद्रीता भृगुपति रूपा जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे कृष्ण अस्तु अहम् एव एका कथा श्रावयामि कथा सर्वे जानन्ति एकस्मिन् समये विवेकानन्द सर्वे जानन्ति ते विदेशे प्रति गतवान् तत्र एकः विदेशिकः तं पृष्टवान् हेलो हाउ आर यू इति तर्हि विवेकानन्दः उक्तवान् नमस्ते इति सः ज्ञातवान् ओहो एषः तु आङ्ग्लभाषा न जानाति भारतीयः एव अस्ति तर्हि हिन्दी एव जानाति अहं हिन्द्याम् एव वार्ता करोमि तर्हि सः उक्तवान् आप कैसे हैं तर्हि महोदय उक्तवान् विवेकानन्दजी ऐ एम् फैन् इति स चिन्तित एवं किम् अस्ति तर्हि सः उक्तवान् एवं पृष्टवान् इति कि महोदय एवं वदतु यदा अहम् आङ्ग्लभाषायाम् उत्तरम् इष्टवान् तर्हि भवान् हिन्द्यां किमर्थम् उक्तवान् इतोपि यदा अहं हिन्द्याम् उक्तवान् तर्हि भवान् आङ्ग्लेन उत्तरं दत्तवान् किमर्थं तर्हि सः महोदय उक्तवन्तः कि पूर्वे भवान् स्वस्य मातुः सम्मानं कृतवान् तर्हि अहमपि स्वस्य मातुः सम्मानं कृतवान् अनन्तरं यदा भवान् मम मातुः सम्मानं कृतवान् तर्हि अहमपि भवतः मातुः सम्मानं कृतवान् यथा विदेशिकः आङ्ग्लेन उत्तरं प्रश्नं कृतवान् किं हौ आर् यू इति तर्हि ते हिन्द्याम् उत्तरं दत्तवान् स्वस्य मातुः भाषा अस्ति हिन्दीभाषा हिन्दीभाषायाम् उत्तरं दत्तवान् पुनः सः यदा हिन्दी उक्तवान् तर्हि सः आङ्ग्लेन उत्तरं दत्तवान् तर्हि कथायाः अभिप्रायः एषा एतदेव अस्ति यदा अस्मान् आङ्ग्लभाषायां या हिन्दीभाषा अन्यभाषायां कापि भाषा भवेत् चिन्ता नास्ति भाषायाः द्वेषः अपि नास्ति किन्तु स्वस्य भाषायाः सम्मानं करिष्यन्ति तर्हि एव अन्यः अपि करिष्यन्ति यथा स्वयमेव कृते यथा सम्मानम् आवश्यकं वर्तते तथैव अन्येषामपि करणीयं तथैव स्वयमेव स्वस्य कृते अपि तदेव सम्मानं प्राप्यते